दशरथकृतं शनिः स्तोत्रम्। नमः कृष्णाय नीलाय शिखिखण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः। नमो नित्यं क्षुधार्ताय नित्यतृप्ताय ते नमः। नमो घोराय रौद्राय भीषणाय करालिने नमो दीर्घाय शुष्काय कालदृष्ट नमोऽस्तु ते। नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्वरो भयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निष्प्रभाय नमो नमः। तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि राज्यं त्वं क्रुद्धो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिता शौरे दैन्यमासु व्रजन्ति ते। ब्रह्मा शक्रो यमश्चैव मुनयः सप्ततारका राज्यभ्रष्टा पतन्तीह तव दृष्ट्यावलोकितः। त्वयावलोकितास्तेऽपि नाशं याति समूलतः। प्रसादं कुरु मे शौरे प्रणत्वा हि त्वमर्थितः। नमः कृष्णाय नीलाय शिखिखण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः। नमो नित्यं क्षुधार्ताय नित्यतृप्ताय ते नमः। नमो घोराय रौद्राय भीषणाय करालिने नमो दीर्घाय शुष्काय कालदृष्ट नमोऽस्तु ते। नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्वरो भयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निष्प्रभाय नमो नमः। तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि राज्यं त्वं क्रुद्धो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिता शौरे दैन्यमासु व्रजन्ति ते। ब्रह्मा शक्रो यमश्चैव मुनयः सप्ततारका राज्यभ्रष्टा पतन्तीह तव दृष्ट्यावलोकितः। त्वयावलोकितास्तेऽपि नाशं याति समूलतः। प्रसादं कुरु मे शौरे प्रणत्वा हि त्वमर्थितः।